तुम्ही जर या चॅनलवर नवीन असाल तर या चॅनलला सबस्क्राईब करा बेल आयकॉनवर क्लिक करा आणि व्हिडिओला लाईक करा अथ श्री कुलदेवी स्तोत्र श्री गणेशाय नम ओम नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी की श्री कुल संरक्षणी माता कौलिक्रकाशिनी वंदे श्रीकुपूजा कूलांबाकूलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति हि संपूर्ण जग्वन्ध्या महाघोरा त्राहिमां शरणाङ्गतं त्रैलोक्यहृदयं शोभे देवीपं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी महादेव महादेवप्रियङ्करी बालानाहितकारिणी कुलवृद्धिकरी माता त्राहिमां शरणांगतम्, गतं चिदक्रीमण्डलं सम्भूता राज्यं वैभवकारिणी भवकारिणी प्रकटिता सुरेशानि वन्दे त्वां राजगौरवम् त्वदीये कुले जातः त्वामेव शरणं गता त्वतः दे त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकम् इदं पुण्यं नित्यं यः सुकृतिपठे तस्य कुले जातः प्रसन्ना परमेश्वरी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी इति श्रीकुलदेवीस्तोत्रं चरणार्पणमस्तु अशाच नवनवीन व्हिडिओसाठी या चॅनलला सबस्क्राईब करा व्हिडिओला लाईक करा आणि बेल आयकॉनवर क्लिक करा